व्यासं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि त्रयम्। कार्यशालायाः पञ्चमं दिनं प्रति सर्वेषां स्वागतम्। अद्यापि तिलकाचार्याः कक्षाम् अनुवर्तयन्तु इति तान् निवेदयामि। धन्यवादः। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्ततेऽर्थभावेन प्रक्रिया जगतो यतः। अत्र उपस्थितान् गुरुजनान् नत्वा यः विषयः समाक्रान्तः तं विषयम् अद्यापि अनुवर्तयिष्यामि। ह्यः तत्र कथम् अर्थः निर्णीयते इति प्रश्नः आसीत्। एतं प्रश्नमाश्रित्य केचन विचाराः प्रस्तुताः। तत्र आदौ कानिचन वाक्यानि अस्माभिः दृष्टानि। अत्र विद्यमानस्य पदस्य अर्थः कथं निर्णीयते इति प्रश्नेन अस्माभिरारब्धम्। एवञ्च किं ज्ञातम् अस्माभिः इति चेत् प्रथमतः अस्माकं ज्ञानमस्ति। उदाहरणार्थम् अस्मिन् उदाहरणे नरसिंहस्य कथा अस्माभिः श्रुता अस्ति। एवञ्च पुराणेषु इतिहासपुराणेषु एषा कथा दृष्टा, कथा अन्यैः श्रुता। एवञ्च कथायाः ज्ञानमस्ति इति कारणेन यदा वाक्यानि दृश्यन्ते तदा अस्माभिः तत्र कः अर्थः इति निर्धार्यते। सम्बद्धं पदमस्ति उत न इत्यादिकम् अवलोक्य ह्यः तत्र अंशः दृष्टः, संयोगः विप्रयोगः इत्यादीनाम्। एवञ्च सम्बद्धं स्तम्भं विदार्य इत्यस्ति, अतः नरसिंहो नाम भगवान् भवितुमर्हति। उमेशः इत्यस्ति, अतः भवितुं नार्हति। इत्येवं केन पदेन सह सम्बन्धः वर्तते, केन पदेन सह सम्बन्धः भवितुं नार्हति इत्यादिकं परिशील्य अस्माभिः अस्य पदस्य कः अर्थः इति निर्णीयते। एवञ्च एवम् अर्थः निर्णेतव्यश्चेत् प्रथमतः विषयज्ञानम् अपेक्षितं। ज्ञानमस्ति चेदेव, उदाहरणार्थं नरसिंहस्य कथा ज्ञाता चेदेव तदा अयमर्थः इति निर्णेतुं शक्यते। यदि कथा एव न ज्ञाता अथवा विषयः एव न ज्ञातः तर्हि तदा एकः अयं कः अर्थः इति निर्णेतुं न शक्यते। अतः विषयज्ञानं प्रधानं। विषयज्ञाने सति संयोगादिना अस्माभिः अर्थः निर्णीयते। अतः एव तत्र एकं पदमस्ति चेत् अर्थः निर्णेतुं न शक्यते। अतः वाक्यपदीये उक्तं यद्यपि इन्द्रियाणां सर्वेषां किञ्चित् सामर्थ्यमस्ति, ऋते देहात् यथा कार्यं न कल्पते एवं वाक्येभ्यः प्रविभक्तानां पदानाम् अर्थवत्ता नास्ति। अर्थः अस्ति चेदपि प्रयोजनं नास्ति, अतः तत्र अर्थवत्ता नास्ति इत्युच्यते। वाक्ये संयोगादिना पदस्य अर्थः अपि अस्माभिः निर्णीयते। तत्र बहवः अंशाः दृष्टाः, अन्येपि अंशाः भवितुमर्हन्ति, किन्तु संयोगः विप्रयोगः इत्यादिना अस्य पदस्य कः अर्थः इति निर्णीयते। इतोपि कानिचन उदाहरणानि दृष्ट्वा ततः अग्रे सरामः। तत्र अन्यं कञ्चन श्लोकं स्वीकुर्मः। रघुवंशस्यैव श्लोकः। मन्दः कवियशः प्रार्थी गमिष्यामि विपहास्यतां प्रांशुलब्धे फले लोभात् उद्बाहुरिव वामनः। एवञ्च मन्दः कवियशः प्रार्थी अहं, कालिदासः वदन्नस्ति अहं मन्दः किन्तु कवेः यः यशः तं प्राप्तुमिच्छामि, अतः अहम् इदं काव्यं रचयितुम् इच्छामि। किन्तु मम अयं यत्नः कीदृशः वर्तते? प्रांशुलब्धे फले लोभात् उद्बाहुः वामनः इव इति तत्र किञ्चित् उपमानं वर्तते। अत्र पश्यन्तु, अत्रापि इदानीं प्रांशुः इति किञ्चित् पदमस्ति। कः अर्थः? अंशुः इत्यस्य किरणः इति अर्थः प्रसिद्धः। प्रकृष्टाः अंशवः यस्य सः प्रांशुः इति यदि अर्थः उच्यते तर्हि सूर्यः इत्यर्थः भवति। किरणाः
प्रकृष्टाः किरणाः सूर्यस्यैव प्रसिद्धाः। किन्तु प्रांशुः इत्यस्य इति सूर्यः इति अर्थः परिकल्प्यते तर्हि अन्यैः पदैः सह सम्बन्धः अन्वयः भवितुं नार्हति। यतः प्रांशुलब्धे फले इति अस्ति, फलपदस्यापि बहवः अर्थाः सन्ति। फलं वृक्षे आम्रफलमस्ति इत्यत्र फलपदस्य अर्थः अन्यः। अनेन कार्येण किञ्चित् फलं प्राप्यते इति वदामि चेत् तदा फलस्य अर्थः अन्यः। एवं फलपदस्यापि अनेके अर्थाः सन्ति, किन्तु सूर्यः इति अर्थः स्वीकृतस्ते सूर्येण लभ्यं फलं किम् इति न ज्ञायते। अतः प्रांशुः इति पदस्य अन्यः कश्चन अर्थात् उन्नतः इति अर्थः स्वीक्रियते। उन्नतपुरुषेण लभ्ये फले फलं नाम किम्? अत्रापि उन्नतपुरुषः इति उक्तम्, अतः फलं नाम कस्मिंश्चित् वृक्षे विद्यमानं फलम् इति अर्थः कल्पनीयः। केवलं प्रयोजनम् इति अर्थश्चेत् पुनः अन्वयो न भवति। अतः प्रांशुलब्धे फले नाम कस्मिंश्चित् वृक्षे विद्यमाने फले लोभात् उद्बाहुः, उद्बाहुः उद्धृतः बाहुः येन, उद्धृतहस्तः कश्चन, कः? वामनः। वामनः इत्यस्यापि पुनः अनेके अर्थाः सन्ति। यदि बलेः कथा चेत् वामनः इत्यस्य अन्यः अर्थः। अत्र प्रांशुलभ्यम् इति उक्तत्वात् वामनः नाम कुब्जः, यः न उन्नतः, सः इति अर्थः भवति। उन्नतपुरुषेण यत् लभ्यं फलं तत्र कश्चन कुब्जः प्रवर्तते चेत् यथा अन्ये जनाः तम् उपहसन्ति तद्वत् अहमपि मन्दहसन् कवेः यशसं यदि प्रार्थयामि तर्हि उपहास्यतां गमिष्यामि इति कालिदासः अत्र वदति। एवञ्च कथमत्र अर्थः निर्णीतः? अन्यैः पदैः सह अन्वयः यस्मिन् अर्थे स्वीकृते अन्यैः पदैः सह अन्वयः भवितुमर्हति, सः अर्थः अत्र उपादीयते। अतः प्रांशुः इत्यस्य कश्चन अर्थः निर्णीयते, फलम् इत्यस्य कश्चन अर्थः निर्णीयते, एवं वामनः इत्यस्य कश्चन अर्थः निर्णीयते। पुनश्च न केवलं पदस्य अर्थः, विभक्तीनाम् अर्थः अपि वाक्ये कथम् अन्वयः क्रियते इति आश्रित्य एव विभक्तीनाम् अर्थः अपि निर्णीयते। वाक्यं नाम तिङन्तं वाक्यम्, एवञ्च तिङन्तेन सह कीदृशः सम्बन्धः अत्र अभिप्रेतः इति आश्रित्य विभक्त्यर्थस्यापि निर्णयः क्रियते। अस्मिन् उदाहरणे क्रियापदं किमस्ति? अत्र गमिष्यामि उपहास्यताम् इति वर्तते। गमिष्यामि इति क्रियापदम्। गमिष्यामि इति अस्ति अहम् इति भवेत्। अत्र यद्यपि अहम् इति पदं श्लोके नास्ति, तथापि अध्याह्रियते। कथं ज्ञातम् अध्याहर्तव्यम् इति? अन्वयार्थं पुनः, अतः पदम् अध्याह्रियते। मन्दः कवियशः प्रार्थी इति तस्य विशेषणानि। उपहास्यताम् इति कर्म। अत्र पश्यन्तु, प्रांशुलभ्ये फले इति सप्तमी विभक्तिः प्रयुक्ता अस्ति। सप्तम्याः कः अर्थः? आधारः, अर्थात् अधिकरणकारकस्य सप्तमी विभक्तिः भवति। किन्तु अधिकरणकारकं भवेत् चेत् सः आधारः भवेत्। कस्य आधारः? कर्तुः क्रियायाः अथवा कर्मणः क्रियायाः आधारः भवेत्। तादृशः आधारः अधिकरणम् इति कथ्यते। बालकः कटे उपविशति इति उक्ते तत्र बालकस्य या उपवेशनक्रिया तस्य आधारः कटः, अतः तस्य अधिकरणसंज्ञा भवति। किन्तु अस्मिन् उदाहरणे प्रांशुलभ्ये फले इति सप्तमी वर्तते, किन्तु कस्याः क्रियायाः आधारः इति न ज्ञायते। तादृशं किमपि पदं नास्ति अत्र। कर्ता कः? अहम् इति यदि अध्याह्रियते, अथवा वामनः इति यदि अत्र उपमाने विद्यमानं पदं स्वीक्रियते चेत् वामनस्य कस्याः क्रियायाः
फलमाधारः इति न ज्ञायते। किमपि पदं न प्रयुक्तं, केवलं फले लोभात् उद्बाहुः वामनः इव एतावदेव अस्ति। एवञ्च अन्वयः न भवति इत्यतः क्रियापि अस्माभिः अध्याह्रियते। यद्यपि श्लोके नास्ति पदं, किन्तु सप्तमी विभक्तिः प्रयुक्ता। सप्तमी विभक्तिश्चेत् काचित् क्रिया भवेत् कर्तुः अथवा कर्मणः। अत्र तु कर्तृपदं वर्तते अहमिति, तस्य काचित् क्रिया भवेत्, यस्याः क्रियायाः आधारः फलं भवेत्, तदा एव अधिकरणसंज्ञा सप्तमी भवितुमर्हति। एवञ्च काचित् क्रिया अस्माभिः ऊहनीया भवति। का क्रिया भवितुमर्हति? प्रवृत्ते इति मया योजितम्। प्रांशुलभ्ये फले प्रवृत्तः वामनः इव। यद्यपि इदं पदं नास्ति, किन्तु वामनस्य का क्रिया? प्रवृत्तिः। कुत्र प्रवृत्तिः? फले, फलस्य प्राप्तौ प्रवृत्तिः। एवञ्च फलविषये प्रवृत्तिः इति इदानीं वक्तुं शक्यते। अतः किं भवति? आधारः, वैषयिकः आधारः फलं। तस्मात् अधिकरणसंज्ञा सप्तमी विभक्तिः इति। सप्तम्याः सप्तमी विभक्तिः कथम् इति वक्तुं शक्नुमः, किन्तु वक्तुमपि किं कर्तव्यं भवति? काचित् क्रिया अध्याहरणीया भवति। एवं तत्र न केवलं पदार्थनिर्णयः, विभक्त्यर्थनिर्णयः, किं पदम् अध्याहर्तव्यम्, इदं सर्वमपि तत्र वाक्यस्य अन्वयः। वाक्ये कानि पदानि प्रयुक्तानि, तैः सह कीदृशः सम्बन्धः भवितुमर्हति इति आश्रित्य एते सर्वेपि अंशाः श्लोके अथवा वाक्ये निर्णीयन्ते। एवम् अन्यदेकम् उदाहरणं रघुवंशस्य एव। रघूणाम् अन्वयं वक्ष्ये तनुवाग् विभवः अपि सन् तद्गुणैः करणमागत्य चापलाय प्रचोदितः। अहं तनुवाक् विभवः, वागेव विभवः सम्पत्, किन्तु मम वाक् सम्पत् अल्पा एव। तथापि अहं काव्यं रचयितुम् इच्छामि। किमर्थं? तद्गुणैः करणमागत्य चापलाय प्रचोदितः। तद्गुणैः रघूणां, वंशीयानां गुणैः अहं प्रचोदितः। ते करणमागत्य, करणेन्द्रियम् आगत्य पीडयन्तः सन्ति। अतः अहं रघूणां विषये वक्तुम् इच्छामि इति कालिदासः वदति। अत्र पश्यन्तु, प्रथमतः पदार्थः। इदानीं कर्णः, कर्णमागत्य इत्यस्ति। कर्णपदस्यापि बहवः अर्थाः सन्ति, किन्तु अत्र कः अर्थः स्वीक्रियते चेत् अन्वयः भवति? कर्णं नाम श्रोत्रेन्द्रियम् इति यदि अर्थः स्वीक्रियते, तर्हि अन्यैः पदैः सह सम्बन्धः, अन्वयः भवितुमर्हति। अतः श्रोत्रेन्द्रियम् इति अर्थः स्वीक्रियते। एवं चापलपदस्य व्याकरणरीत्या एव अर्थद्वयमस्ति, व्युत्पत्त्या एव। चपलस्य कर्म चापलं भवति, चपलस्य भावः अपि चापलं भवति। यथा चौर्यम् इत्यत्र अर्थद्वयमस्ति। चोरस्य कर्म अपि चौर्यं, चोरस्य भावः, भावः नाम इदानीं मनुष्यस्य भावः मनुष्यता, घटस्य भावः घटता। तद्वत् चपलस्य भावः चापलम् अपि भवितुमर्हति, चापलं, चपलस्य कर्म अपि चापलम्। एवम् अर्थद्वयमस्ति व्युत्पत्त्या एव। किन्तु कः अर्थः अत्र युज्यते? चपलस्य भावः इति चेत् प्रचोदितः इत्यनेन अन्वयः भवितुं नार्हति। चपलता प्रचोदिता इति किमपि भवेत्, किन्तु प्रचोदितः इत्यनेन अन्वयः न शक्यते। एवञ्च कर्म इति चेत् चपलः, चपलो नाम कः? यः अविचिन्त्य कार्यं करोति सः चपलः, अविचिन्त्यकारी चपलः। चपलस्य कर्म कर्तुं, चपलस्य कर्म इति यदि अर्थः स्वीक्रियते, तदा प्रचोदितः इत्यनेन अन्वयः भवितुमर्हति। चपलस्य कर्म कर्तुं प्रचोदितः इति। किन्तु तथापि एकः क्लेशः अस्ति। कः क्लेशः?
यदि अन्वयः कर्तव्यः इतोप्येकं क्रियापदम् अपेक्षितं क्रियाबोधकं पदं चपलस्य कर्म इति चापलपदस्य अर्थः चपलस्य कर्म कर्तुं प्रचोदितः इति वक्तव्यं केवलं प्रचोदितः इत्यनेन न अलं भवति चपलस्य कर्म कर्तुं प्रचोदितः एवं कर्तुम् इत्यपि पदम् अपेक्षितम् तेन विना अत्र अन्वयः भवितुं नार्हति किन्तु कर्तुम् इति पदं नास्ति केवलं चापलाय प्रचोदितः इति वर्तते तर्हि व्याकरणे किमुच्यते कथम् एतादृशस्थाने तत्र प्रयोगस्य साधुत्वम् उच्यते इति चेत् तुमुनः यत्र तुमुन् प्रत्ययः तुमुन्नन्तं रूपं प्रयोक्तव्यं तत्र तुमुनन्तं रूपं न प्रयुक्तं चेत् तदा तुमुनन्तक्रियायाः यत् कर्म तस्मात् चतुर्थी विभक्तिः भवति अर्थात् अत्र किं भवेत् चपलस्य कर्म कर्तुं प्रचोदितः इति वस्तुतः वाक्यं भवेत् चपलस्य कर्म कर्तुं कर्म इति द्वितीया विभक्तिः क्रिया चपलस्य क्रियां कर्तुं चपलस्य कर्म कर्तुं प्रचोदितः किन्तु तुमुनन्तं पदमेव न प्रयुक्तं चेत् तदा किं भवति चतुर्थी विभक्तिः प्रयोक्तुं शक्यते एवञ्च चापलं कर्तुं प्रचोदितः इति वक्तव्ये कर्तुम् इति पदं न प्रयुक्तम् इत्यतः चापलाय प्रचोदितः इति चतुर्थी विभक्तेः प्रयोगः एवं कथम् अर्थः निर्णीतः नाम तत्र तुमुनः प्रयोगः कर्तव्यः इति कथम् अर्थः निर्णीतः अन्यैः पदैः सह अन्वयार्थं तुमुनन्तं पदम् अपेक्षितम् यतः चतुर्थी विभक्तेः बहवः अर्थाः सन्ति कथं निर्णीयते अत्र अयमेव अर्थः युज्यते इति यः अर्थः आद्रियते चेत् पदान्तरेण अन्वयः भवितुम् अर्हति सः अर्थः स्वीक्रियते अतः तत्र कर्तुम् इति पदम् अध्याह्रियते चेदेव प्रचोदितः इति पदेन सह अन्वयः सम्भवति अतः तत्पदं न प्रयुक्तम् अतः एव चतुर्थी अस्ति इति अस्माभिः अर्थः कल्प्यते एवं कर्णम् आगत्य चापलाय प्रचोदितः सन् रघूणाम् अन्वयं वक्ष्ये अत्र पश्यन्तु पुनश्च प्रधानक्रिया एका अस्ति वक्ष्ये इति तद्विहाय अपि क्रियाबोधकपदानि सन्ति आगत्य इत्यनेनापि क्रिया बोध्यते प्रचोदितः इत्यनेनापि क्रिया बोध्यते सर्वाणि पदानि वक्ष्ये इति क्रियया सह एव सम्बद्धानि न उदाहरणार्थं कर्णम् इति पदम् आगमनक्रियायाः कर्म कर्णमागत्य श्रोत्रेन्द्रियम् आगत्य तस्य कर्मपदं भवति वक्ष्ये इत्यस्य न किन्तु तद्गुणैः इति पदमस्ति तस्य कुत्र अन्वयः आगत्य इत्यत्र अन्वयो न तद्गुणैः प्रचोदितः तद्गुणैः चापलाय प्रचोदितः एवञ्च प्रचोदितः इत्यनेन सह अन्वयः क्रियते किमर्थं क्रियते प्रचोदितः इति क्त प्रत्ययः अस्ति क्त प्रत्ययश्चेत् सामान्यतः कर्मणि प्रयोगः भवति अर्थात् कर्तुः तृतीया विभक्तिः भवेत् कर्मणि प्रयोगे तद्गुणैः इति तृतीया विभक्तिः दृश्यते अतः प्रचोदनक्रियायाः कर्तृपदं तद्गुणाः प्रचोदयन्ति तद्गुणैः प्रचोदितः कर्मणि प्रयोगः एवम् अतः प्रत्ययः अस्ति इति कारणेन तद्गुणैः इति पदस्य अन्वयः प्रचोदितः इति पदेन सह इति निर्णयः क्रियते अतः एव आगत्य इति पदमस्ति चेदपि तेन सह अन्वयः न वक्ष्ये इति क्रियापदमस्ति चेदपि तेन सह अपि अन्वयो न तृतीया विभक्तिम् आश्रित्य प्रचोदितः इत्यनेन सह अन्वयः इति निश्चीयते एवं चापलाय इत्यस्यापि आगत्य इत्यनेन सह अन्वयः न भवति वक्ष्ये इत्यनेन सह अपि अन्वयः न भवति
चापलाय प्रचोदितः इति अनया क्रियया सह अन्वयः क्रियते। केवलम् अन्वयम् इत्यस्य एव वक्ष्ये इति प्रधानक्रियया सह अन्वयः। अहम् इति तु अस्ति एव कर्तृपदं, तनुवाङ् विभवः अपि अन्वयं वक्ष्ये। एवञ्च एकं कर्तृपदम् एकं कर्मपदं विशेषणानि सन्ति कर्तृपदस्य। अन्यानि पदानि अन्यैः पदैः क्रियापदैः सह सम्बद्धानि वर्तन्ते। एवं तत्र अर्थनिर्णयकाले एकं पदमस्ति चेत् अतः एव उक्तम् अर्थः निर्णयितुं न शक्यते। यदा किञ्चित् वाक्यं भवति तदा सामान्यतः बह्व्यः क्रियाबोधकानि बहूनि पदानि भवन्ति। कया क्रियया सह कीदृशः सम्बन्धः वर्तते इति आश्रित्य पदानाम् अर्थः, विभक्तीनाम् अर्थः, एते सर्वेपि अर्थाः निर्णीयन्ते। एवम् अन्यत् किञ्चित् विशिष्ट उदाहरणानि तत्र पश्यन्तु। अगजानन पद्मार्कम् इति अस्ति। सामान्यतः कः अर्थः बुध्यते? अगजानन, न गजानन, अगजानन, न अश्वः अथवा न गजः अगजः इतिवत् नैसमासः इति सामान्यतः अर्थः बुध्यते। किन्तु सः अर्थः स्वीक्रियते चेत् गजाननम् इत्यनेन सह अन्वयः न भवति। गजाननम् उपास्महे इति अस्ति। अगजानन, गजाननः न इति अन्वयः चेत् गजाननम् उपास्महे इत्यनेन अन्वयः न भवति। अतः किं क्रियते? अन्यः एव अर्थः पदस्य उच्यते। कथम्? अगजा, अगः, अगः नाम पर्वतः, पर्वतस्य पुत्री अतः अगजा। अगजायाः आननम् अगजाननम्, पार्वत्याः आननं मुखम्, पार्वत्याः मुखमेव पद्म, अगजानन पद्म। अगजानन पद्माय अर्कः। पद्मस्य विकासः कदा भवति? यदि सूर्यः वर्तते तदा पद्मस्य दलानां विकासः भवति। अतः पद्माय अर्कः, पद्मार्कः इति। एवं तत्र पुनः पद्माय इत्यत्रापि चतुर्थी समासस्वीकाराय अपि क्लेशः अस्ति। तथापि प्रयोगः अस्ति इति कारणेन समासः स्वीक्रियते। अतः अर्थमाश्रित्य एते सर्वेपि अंशाः निर्णीयन्ते। एवम् अग्रिमपङ्क्तौ अपि अनेकदन्तं भक्तानाम् एकदन्तम्। यदि एकदन्तः तर्हि अनेकदन्तो न। अनेकदन्तश्चेत् एकदन्तम् उपास्महे इति न भवति। अतः कश्चन अन्यः अर्थः वक्तव्यो भवति। कः अर्थः उच्यते? अनेकदं तं भक्तानाम्, अनेकं ददाति इति अनेकदः, तम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। एवम् अन्वयम् आश्रित्य अत्र यदि परस्परविरुद्ध अर्थः लभ्यते, अतः अन्वयः केन पदेन सह अन्वयः कर्तव्यः इति आश्रित्य कथम् अर्थः वक्तव्यः इति निर्णीयते। किन्तु अन्यः कश्चन अलङ्कारः अस्ति, श्लेषालङ्कारः इति उच्यते। तदा अर्थद्वयमपि युज्यते। एकस्य वाक्यस्य अर्थद्वयं भवितुमर्हति। तदा किं भवति? अर्थद्वयस्य स्वीकारेपि कोऽपि विरोधः न भवति, केन पदेन सह अपि विरोधः न भवति। तदा एकस्य वाक्यस्य अर्थद्वयमपि स्वीक्रियते। उदाहरणं दर्शयिष्यामि। इदं किञ्चित् वाक्यमस्ति। सर्वतो माधवः पायात् सः यो गङ्गामदीधरत्। अत्र अर्थद्वयस्वीकारेपि अन्वये पदान्तरेण सह सम्बन्धे कोऽपि क्लेशः न भवति। अर्थद्वयं किम्? प्रथमः अर्थः सर्वदा उमाधवः, धवः इत्यस्य पतिः इति अर्थः वर्तते। उमायाः धवः, उमायाः पतिः कः? विष्णुः। सर्वदा उमायाः धवः पायात् सः यः अगम, अगम पर्वतं,
विष्णु यत्र कृष्णरूपेण पर्वतम् अदीधरत्। एवं गाम् गोपदस्य अर्थाः यद्यपि बहवः सन्ति किन्तु विष्णुः इति अर्थः स्वीकृतः इत्यतः गाम् इत्यस्य भूमिः इत्यर्थः। वराहरूपेण भूमिम् अदीधरत्, अतः सर्वदा इति भवेत्, सर्वदः इत्यपि भवितुमर्हति, सर्वदो इति खलु अस्ति। सर्वं ददाति इति सर्वदः इत्यपि शक्यते। सर्वदः माधवः मायाः धवः, उमा चेत् ईश्वरः इति अर्थः भवति, अतः सर्वदः माधवः, आमाम् उमा इति न, उमा चेत् शिवः इति अर्थः स्यात्। एवञ्च सर्वदः माधवः पायात् सः यः अगं गाम् अदीधरत्। एवञ्च अत्र एवम् अन्वये कृतेपि कुत्रापि विरोधः नास्ति, केन पदेन सह अपि विरोधः नास्ति, अतः अयमपि अर्थः युज्यते। द्वितीयः अपि अर्थः यः मया आदौ उक्तः उमाधवः इति, सर्वदा उमाधवः पायात् सः यः गङ्गाम् अदीधरत्, इदानीमपि विरोधो नास्ति, सन्धौ अपि क्लेशो नास्ति। सर्वदा उमा सर्वदोमा इति भवत्येव, सर्वदः इति चेदपि विसर्गसन्धिः भवति, सर्वदोमाधवः इति भवति। एवञ्च कथञ्चिदपि अर्थद्वय स्वीकारे अत्र विरोधो नास्ति, अतः एतादृशस्थानेषु अर्थद्वयमपि अङ्गीक्रियते, अतः निर्णेतुं न शक्यते अयमेव अर्थः इति निर्णेतुं कष्टम्। यदि कश्चन विष्णुभक्तः इदं वाक्यं प्रयुङ्क्ते तर्हि प्रायः विष्णोः विषये इति वक्तुं शक्येत, अर्थात् इतोपि अन्ये विषयाः अपेक्षिताः। यदि नास्ति अर्थद्वयमपि भवितुमर्हति। एवमत्रापि अब्जेन त्वन्मुखम्, आमां क्लेशः अलङ्कारः अयम्, अब्जेन त्वन्मुखं तुल्यं हरिणाहितशक्तिना इति अस्ति। अत्रापि हरिपदस्य बहवः अर्थाः वर्तन्ते। एवञ्च सूर्येण इति एकः अर्थः, अब्जेन कमलेन त्वन्मुखं तुल्यं हरिणाहितशक्तिना, सूर्येण कृताशक्तिना। एवञ्च यदा सूर्यः उदेति तदा तत्र कमलं विकसितं भवति, अतः सूर्येण कृताशक्तिना अब्जेन त्वन्मुखं तुल्यम् इति उक्तेपि अर्थः युज्यते। एवं अन्यः अर्थः स्वीक्रियते चेत् हरिः इत्यस्य मृगः, मृगो नाम हरिणः, अयमपि अर्थः अस्ति। अतः मृगेण कृतसङ्गेन हरिणा हितशक्तिना, मृगसङ्गः कस्य अस्ति, चन्द्रस्य अस्ति इति प्रसिद्धिः वर्तते। चन्द्रे मृगाङ्कः इति चन्द्रस्य अन्यत् नाम। एवञ्च मृगेण चन्द्रेण कृतशक्तिना, चन्द्रेण न मृगेण कृतशक्तिना, अर्थात् चन्द्रेण तुल्यं मुखमस्ति इति उक्ते अपि अत्रापि किं विरोधः, अर्थात् अर्थदृष्ट्या अन्वयः भवत्येव। एवं यदा एकस्य वाक्यस्य बहवः अर्थाः निर्णेतुं शक्यन्ते, कोऽपि विरोधः नास्ति, तदा बहवः अर्थाः भवितुमर्हन्ति। अन्यथा तत्र केन पदेन सह सम्बन्धः वर्तते इत्याश्रित्य अर्थस्य निर्णयः क्रियते। अन्यः कश्चन विचारः, गतपाठेऽपि कश्चन प्रश्नः आसीत्, अतः तत्र कथम् अर्थः निर्णीयते, अयमेव अर्थः इति कथं निर्णीयते। उदाहरणार्थम् अत्र काचित् चर्चा अस्ति ब्रह्मसूत्रे, अथातो ब्रह्मजिज्ञासा इति प्रथमं सूत्रं। तत्र ब्रह्मणः इति षष्ठ्याः कः अर्थः इति विषये चर्चा कृता। मया
किमस्ति ब्रह्मणः जिज्ञासा ब्रह्म जिज्ञासा इति विग्रहवाक्यम् ब्रह्म च वक्ष्यमाणलक्षणं जन्माद्यस्य यतः इति अतः एव न ब्रह्मशब्दस्य जात्याद्यर्थान्तरम् आशङ्कनीयम् अत्र पश्यन्तु कथं निर्णीतः ब्रह्म इति पदस्य बहवः अर्थाः वर्तन्ते एवञ्च ब्रह्मपदस्य अयमेव अर्थः इति कथं निर्णीयते अग्रिमसूत्रं जन्माद्यस्य यतः इति अस्ति तत्र ब्रह्मणः विषये चर्चा वर्तते अतः तत्र यद्विषये चर्चा अस्ति तदेव अस्मिन् सूत्रेपि उक्तम् एवञ्च अग्रिमसूत्रे या चर्चा अस्ति तदाश्रित्य अस्मिन् सूत्रे ब्रह्मपदस्य कः अर्थः इति निर्णयः क्रियते एतावदेव वाक्यं चेत् अर्थः निर्णेतुं न शक्यते ब्रह्म इत्यस्य ब्राह्मण इत्यपि अर्थः स्यात् अथवा ब्राह्मणग्रन्थः इत्यपि अर्थः स्यात् अथवा ब्रह्म इत्यस्य वेदः इत्यपि अर्थः अस्ति एव एवं बहवः अर्थाः भवितुमर्हन्ति अर्थनिर्णयः अन्ये सम्बद्धाः किं किम् अस्ति पूर्वत्र किम् उक्तम् उत्तरत्र किम् अस्ति इदं सर्वम् आश्रित्य कः अर्थः इति निर्णयितुं शक्यते एवञ्च अतः एव न ब्रह्मशब्दस्य जात्याद्यर्थान्तरम् आशङ्कनीयम् इति उक्तम् इदानीं तत्र विभक्तिविषये चर्चा ब्रह्मणः इति कर्मणि षष्ठी न शेषे शेषे अपि षष्ठी विभक्तिः भवितुमर्हति शेषे अर्थात् सम्बन्ध षष्ठी एवं कर्मणः अपि कर्मार्थेपि षष्ठी विभक्तिः भवितुमर्हति एवञ्च कः अर्थः अत्र इति प्रश्नः अतः किमुच्यते ब्रह्मणः इति कर्मणि षष्ठी न तु शेषे सम्बन्धार्थे षष्ठी न किन्तु कर्मणि षष्ठी वर्तते कथं ज्ञातं भवद्भिः उक्तम् अतः ज्ञातम् उत किमपि अत्र युक्तिः अस्ति चेत् युक्तिरुच्यते जिज्ञास्यापेक्षत्वात् जिज्ञासायाः जिज्ञासा चेत् जिज्ञास्यं किम् इति प्रश्नः भवति अहं जानामि इति यदि वदामि किं जानामि किं जानाति इति प्रश्नः कर्म किम् इति प्रश्नः सहजतया भवति एवं ज्ञातुं जिज्ञासा ज्ञातुम् इच्छा इति यदि उच्यते किं ज्ञातुम् इच्छामि इति प्रश्नः भवत्येव अतः जिज्ञास्य सर्वदापि जानामि इत्युक्ते किं जानामि इति प्रश्नः भवति अतः कर्मपदमेव अत्र इष्टं सम्बन्धार्थे इति यदि वदामः तर्हि कर्म किम् इति उक्तं न भवति अतः कर्मणि एव षष्ठी इति स्वीकर्तव्यं जिज्ञास्य अपेक्षत्वात् जिज्ञासायाः जिज्ञास्यान्तर अनिर्देशाच्च अन्यत् किमपि कर्मपदं स्यात् खलु इदमेव किमर्थं स्वीकर्तव्यं भवद्भिः इति चेत् न उक्तम् अन्यत् भवितुम् अर्हति यदि उक्तं किन्तु अस्मिन् सूत्रेपि न उक्तम् अग्रिमेण सूत्रेणापि कर्मपदं किम् इति न उक्तम् अतः अन्यत् किमपि कर्म स्यात् इति वक्तुं न शक्यते इदमेव कर्मपदं ब्रह्म एव जिज्ञासायाः कर्मपदं भवेत् अतः निर्णीयते अत्र कर्मणि एव षष्ठी न तु सम्बन्धार्थे तदा पुनः प्रश्नः क्रियते ननु शेषषष्ठी परिग्रहेऽपि ब्रह्मणः जिज्ञासा कर्मत्वं न विरुध्यते सम्बन्धसामान्यस्य विशेषनिष्ठत्वात् सम्बन्धार्थे षष्ठी इत्युक्ते सर्वेपि सम्बन्धाः ग्रहीतुं शक्यन्ते एव कर्म इत्यपि कश्चन सम्बन्धः एव कर्तृत्वेन सम्बन्धः कर्मरूपेण सम्बन्धः सर्वोऽपि सम्बन्धः एव अतः सम्बन्धार्थे इति उक्तं चेत् सर्वेपि अर्थाः अन्तर्भवन्ति विशेषेण किमर्थं वक्तव्यं कर्मणि एव इति सम्बन्धार्थे इति वदामः सर्वम् आगतं खलु इति चेत् तदा उच्यते न प्रत्यक्षं ब्रह्मणः कर्मत्वम् उत्सृज्य सामान्यद्वारेण परोक्षं कर्मत्वं कल्पयतः व्यर्थः प्रयासः किमर्थम् एवम् अर्थः करणीयः यदा साक्षात् जानामि किं जानाति किमपि तत्र विषयं जानामि साक्षादेव वक्तुं शक्यते तदा साक्षात् यदा कर्मपदम् इदमेव इति ज्ञायते तदा इदं कर्मपदं न अत्र सम्बन्धार्थे षष्ठी इदं कर्म इति ऊहनीयम् इत्यादि परोक्षरूपेण किमर्थं वक्तव्यं साक्षादेव इदं कर्मपदम् इति ज्ञायते चेत् कर्मणि षष्ठी इति अङ्गीकुर्वन्तु परोक्षतया सम्बन्धार्थे इत्युक्त्वा इदं कर्म भवितुमर्हति इत्यादि यदि स्वीक्रियते तर्हि अयं व्यर्थः प्रयासो भवति एवञ्च अत्र किं चिन्तनीयम् इति चेत् कथम् अर्थः निर्णीयते तदर्थम् अहं दर्शयन् अस्मि
अयमेव अर्थः इति निर्णयः कथं क्रियमाणः अस्ति भाष्ये न व्यर्थः इति पुनः उच्यते। ब्रह्माश्रित अशेष विचार प्रतिज्ञा स्तु ब्रह्मसम्बद्धाः बहवः विचाराः सन्ति, सर्वेपि विषयाः अत्र चर्च्यन्ते इति कारणेन सम्बन्धार्थे षष्ठी इत्येव वदामः। ब्रह्म कर्मणि षष्ठी चेत् केवलं तद्विषये एव चर्चा, अन्येषु विषयेषु जिज्ञासा न क्रियते इति अर्थः स्यात्। तथा न सर्वेपि विषयाः चर्च्यन्ते इति कारणेन अत्र सम्बन्धार्थे षष्ठी इति वदतु इति चेत् न न न इति उच्यते पुनः। यदि प्रधानविषयः कः इति उच्यते चेत् सम्बद्धाः विषयाः चर्च्यन्ते एव। यथा अत्र उदाहरणं दत्तं, राजा गच्छति इत्युक्ते परिवारः गच्छति इत्येव अर्थः, केवलं राजा न गच्छति कुत्रापि, परिवारेण सह एव गच्छति। एवं ब्रह्मणः विषये ब्रह्म जिज्ञासायाः कर्म इति उक्तं चेत् सम्बद्धाः विषयाः चर्चनीयाः एव भवन्ति। अतः विशेषेण तत्सर्वं वक्तव्यं न भवति। अतः कथं निर्णयः क्रियते? अतः कर्मणि षष्ठी इति स्वीकुर्मः चेत् तदा सर्वेपि अंशाः युज्यन्ते। सम्बन्धार्थे इति स्वीक्रियते चेत् अत्र अन्वयः न भवति। न केवलं तत् अन्येषु वेदेषु कर्मत्वेनैव उक्तं, तत् विजिज्ञासस्व इति रूपेण कर्मपदत्वेन एव ब्रह्मणः, यत्र ब्रह्मणः जिज्ञासा विषये चर्चा अस्ति, सर्वत्र अन्यत्रापि कर्मत्वेन एव प्रयोगः कृतः अस्ति। अतः कर्मणि षष्ठी इति निर्णयः क्रियते। एवञ्च एकं पदं ब्रह्मणः जिज्ञासा ब्रह्मजिज्ञासा एतावदेव विभक्तिः प्रयुक्ता, किन्तु विभक्तेः कस्मिन् अर्थे अत्र विभक्तिः अस्ति इति ज्ञातव्यं चेत् तदा केवलं व्याकरणज्ञानेन निर्णयितुं न शक्यते। व्याकरणज्ञानेन किं भवति? कर्मणि षष्ठी शेषे षष्ठी इति एतावत् निर्णयितुं शक्यते। किन्तु कः अत्र अर्थः उपादेयः इति ज्ञातव्यं चेत् तदा अन्ये बहवः विषयाः ज्ञातव्याः भवन्ति। यथा अत्र वेदे कथं चर्चा अस्ति इति ज्ञातव्यं, कथं तत्र प्रधान सम्बद्धाः विषयाः सन्ति चेदपि तत्र प्रधानरूपेण निरूपणं क्रियते चेत् का हानिः कः गुणः इत्यादि अन्ये विषयाः यदि ज्ञाताः सन्ति तर्हि एव कः अर्थः युज्यते इति निर्णयः कर्तुं शक्यते। अतः एवञ्च अत्र यदि पुनः वयं श्लोकं प्रति गच्छामः, अत्र किमुक्तं? विशेष स्मृतिहेतवः इति एतावदेव उक्तम्। एते सर्वेपि विशेष स्मृतिहेतवः। अर्थात् यदि स्मृतौ अस्ति बहवः अंशाः, अर्थात् नरसिंहपदस्य एते एते अर्थाः भवितुमर्हन्ति इति यदि वयं जानीमः, तर्हि कः अर्थः अत्र स्वीकर्तुं शक्यः इति निर्णेतुम् एते सर्वेपि सहकुर्वन्ति। यदि स्मरणम् अर्थात् स्मृतौ एव विषयो नास्ति तर्हि एतेपि उपकाराय न भवन्ति। एवञ्च विषयज्ञानं बहवः विषयाः यदि ज्ञाताः तर्हि तत्र अयं कः अर्थः इति निर्णेतुं शक्यते। अतः एवञ्च विशेषस्मृतिहेतवः संयोगादयः। एवञ्च आदौ स्मृतिः भवेत्। स्मृतिः कथं भवति? तर्कसङ्ग्रहस्य विषयं वदन्नस्मि। तत्र अनुभवः, अनुभवेन स्मृतिः जायते। अनुभवो नाम कः? तत्र प्रत्यक्षं किमपि पश्यामः, इन्द्रियेण पश्यामः, तेन किञ्चित् ज्ञानम् उदेति। अथवा ग्रन्थान् पठामः, रामायणादीन् पठामः, तेन कारणेन किञ्चित् ज्ञानम् उदेति। इदं सर्वम् अनुभवः, प्रत्यक्षम्, अनुमितिः, शाब्दः, इदं सर्वम् अनुभवः इति कथ्यते। एवञ्च विषयाः ज्ञाताः सन्ति चेत् तदा स्मृतौ भवति। उदाहरणार्थं नरसिंहविषये स्मृतिरस्ति चेत् आदौ तु अनुभवः अस्ति, अस्माभिः कथा श्रुता अस्ति। एवञ्च शब्दप्रमाणेन अर्थात् शब्दप्रमाणेन ज्ञानम् उत्पन्नमस्ति। अतः स्मृतौ एते विषयाः सन्ति, तेन कारणेन वयं तत् निर्णेतुं शक्नुमः, अयमेव अर्थः अत्र युज्यते इति। यदि स्मृतौ एव विषयो नास्ति तर्हि एतेपि न सहकुर्वन्ति, संयोगादिना किमपि वयं निर्णेतुं न शक्नुमः।
अतः तत्र किम् अत्र स्मर्तव्यम् इति चेत् आदौ विषयज्ञानं ज्ञानस्य भाषायाश्च वाचः च कश्चन सम्बन्धः वर्तते। ज्ञानस्य वाचः कश्चन सम्बन्धः अस्ति। ज्ञानमस्ति चेत् ज्ञानस्य अभिव्यक्तिः वाक् इति परिगण्यते। तद् अग्रे दर्शयिष्यामि। अतः एव इदानीम् उदाहरणद्वयं स्वीकुर्मश्चेत् नरसिंहः हिरण्याक्षस्य निहन्ता इति यदि वदामि एषा वाक् खलु। वाक् तु व्याकरणरीत्या समीचीना एव, विभक्तीनां प्रयोगः सम्यक्तया एव कृतः अस्ति। तथापि इदं वाक्यम् असमीचीनम् इति उच्यते। कथम् असमीचीनम् इति ज्ञातम् इति चेत् तत्र अस्माकं ज्ञानमस्ति नरसिंहस्य विषये कथं चर्चा भवितुमर्हति, कथं चर्चा न भवितुमर्हति इति। अतः इदं वाक्यम् असमीचीनम् इति अस्माभिः निर्णयः क्रियते। अथवा अन्यदेकं रज्जुसर्पेण दष्ट्वा मृतः इति अहं वदामि चेत् रज्जुसर्पो नाम कः? भ्रान्त्या रज्जौ सर्पबुद्धिः, रज्जुं दृष्ट्वा सर्पः इति कश्चन यदि चिन्तयति सा भ्रान्तिज्ञानं रज्जुसर्पः इति उच्यते। एवञ्च रज्जुसर्पेण दंशनं भवितुं नार्हति। निजसर्पः चेत् दशति, भ्रान्तिसर्पः न दशति। अतः रज्जुसर्पेण दष्ट्वा मृतः इति यदि अहं वाक्यं वदामि तदा किं निर्णीयते? इदं तु असमीचीनं वाक्यम्, एवं भवितुं नार्हति इति उच्यते। कथं ज्ञातं? व्याकरणरीत्या सम्यगेव अस्ति वाक्यं, तथापि किमर्थम् असमीचीनम् इति उच्यते इति चेत् अस्माकं ज्ञानमस्ति अत्र। रज्जुसर्पो नाम कः, कीदृशः सर्पः दंशति, कीदृशः सर्पः न दंशति इति एते सर्वे विषयाः ज्ञाताः वर्तन्ते इति कारणेन इदं वाक्यं दृष्ट्वा अस्माभिः निर्णयः क्रियते इदं वाक्यम् असमीचीनम् इति। अतः एव अयं कश्चन श्लोकः वाक्यपदीये अस्ति। न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते वाग्रूपता चेदुत्क्रामेत् अवबोधस्य शाश्वती न प्रकाशः प्रकाशेत सा हि प्रत्यवमर्शिनी। लोके सह प्रत्ययः नास्ति यः शब्दानुगमादृते सर्वं ज्ञानं शब्देन अनुविद्धं भासते। ज्ञानस्य शब्दस्य च कश्चन सम्बन्धः वर्तते। शब्दः ज्ञानानुविद्धः, अर्थात् ज्ञानस्य बाह्यं स्वरूपं शब्दः। ज्ञानम् अस्ति उत न इति कथम् अवगम्यते? शब्दप्रयोगेण अवगम्यते। इदानीं कश्चन रज्जुसर्पेण दष्ट्वा मृतः इति मया वाक्यं प्रयुक्तं चेत् यदि कश्चन वदति इदं वाक्यम् असमीचीनम् इति, तर्हि किं वयं निर्णेतुं शक्नुमः? ओ अयं जानाति कीदृशः सर्पः दंशति कीदृशो न इत्यादि विषये अस्य ज्ञानमस्ति, अतः अयं वदति इदम् असमीचीनं वाक्यम्। एवञ्च शब्दस्य ज्ञानस्य च कश्चन सम्बन्धः वर्तते। अतः तादृशं ज्ञानं नास्ति यः शब्दानुगमादृते। ज्ञानस्य शब्दस्य च कश्चन सम्बन्धः वर्तते। ज्ञानं शब्देन अनुविद्धम् इव भासते। अवबोधस्य शाश्वती वाग्रूपता उत्क्रामेत् चेत् प्रकाशः न प्रकाशेत। यदि ज्ञानस्य शब्दस्य च सम्बन्धः न भवति तर्हि तादृशशब्दः किमपि न प्रकाशयति। शब्दः ज्ञानसम्बद्धः भवेत्। ज्ञानसम्बन्धः नास्ति चेत् शब्दस्य तादृशशब्देन किमपि न ज्ञायते, किमपि न प्रकाशते। अतः तत्र सा प्रत्यवमर्शिनी इति उक्तं। शब्देन ज्ञानस्य अभिलापः निरूपणम् एव प्रत्यवमर्शः। वाक् सर्वदापि प्रत्यवमर्शिनी, ज्ञानं प्रकाशयति वाक्।
यदि ज्ञानेन सह सम्बन्धो नास्ति तर्हि किमपि न प्रकाशयति, तद् व्यर्थं भवति। केवलम् उदाहरणम्। एवञ्च शब्दः कदा प्रकाशयति इति चेत् ज्ञानेन, यथार्थज्ञानेन सह सम्बन्धः भवेत्। यथार्थज्ञानेन सह यदि शब्दस्य सम्बन्धः वर्तते तर्हि शब्दः ज्योतिः भवति अथवा किमपि प्रकाशयति। यदि ज्ञानेन सह सम्बन्धः नास्ति, केवलं शब्दाः प्रयुक्ताः चेत् तेन किमपि न ज्ञायते, तेन किमपि न प्रकाश्यते। उदाहरणं वक्तव्यं चेत् अत्र अयं कश्चन प्रसिद्धः श्लोकः, यस्य कोऽपि अर्थः नास्ति। मृगतृष्णाम्भसि स्नातः खपुष्पकृतशेखरः एषः वन्ध्यासुतः याति शशशृङ्गधनुर्धरः। एवञ्च व्याकरणरीत्या इदम् अत्यन्तसमीचीनमेव वर्तते। छन्दोबद्धम् अनुष्टुप् छन्दः अस्ति, अन्वयः अपि सम्यक्तया एव भवति। एषः वन्ध्यासुतः याति, किन्तु अस्य कोऽपि अर्थः नास्ति। किमर्थं? वन्ध्यायाः सुतः भवितुं नार्हति। वन्ध्या नाम पुत्ररहिता एव वन्ध्या, एवञ्च सुतो न भवितुं नार्हति, किन्तु वन्ध्यासुतः याति इति उक्तम्। सः कीदृशः? शशशृङ्गधनुर्धरः। शशस्य शृङ्गः एव न भवति, किन्तु शशशृङ्गेन निर्मितं धनुः अयं धरति, अतः इदमपि न सङ्गच्छते। खपुष्पकृतशेखरः। एवञ्च आकाशे यत् पुष्पमस्ति तत् अस्य मूर्ध्नि वर्तते, आकाशे पुष्पमेव न भवति, तादृशं पुष्पम् एषः मूर्ध्नि धरति। पुनः कीदृशः? मृगतृष्णाम्भसि स्नातः। मृगतृष्णा नाम वस्तुतः जलं न, भ्रमः एव सः खलु। तादृशजले अयं स्नानं कृत्वा आगतवान्। एवञ्च इदम् अत्र विद्यमानानि सर्वाणि अपि पदानि अयथार्थज्ञानेन भ्रमेण उत्पन्नानि पदानि। यद्यपि अयम् अत्यन्तसमीचीनः श्लोकः, छन्दोबद्धः, अन्वयः अपि भवति सर्वेषां पदानां, यदि पृथक्तया प्रयुज्यन्ते, वन्ध्या इत्यस्य कश्चन अर्थः अस्ति, सुतः इत्यस्यापि कश्चन अर्थः अस्ति, किन्तु अस्य वाक्यस्य कोऽपि अर्थः नास्ति। एवञ्च ज्ञानेन सह, अतः अत्र पूर्वम् उक्तं, ज्ञानस्य वाचः च यदि कोऽपि सम्बन्धः नास्ति तर्हि वाचा किमपि न ज्ञायते, वाक् न प्रकाशते। वाग्रूपता चेत् उत्क्रामेत् अवबोधस्य शाश्वती, अवबोधः ज्ञानं। ज्ञानस्य वाचः यदि सम्बन्धः न भवति तर्हि प्रथमतः ज्ञानमस्ति चेदपि तत् कथं ज्ञायते? वाचा एव ज्ञायते। वाक् ज्ञानेन सह सम्बद्धः न, तथैव वाक् प्रयुज्यते चेत् तदा वाचः कोऽपि अर्थः न भवति। एवञ्च अयं शून्यार्थकः श्लोकः, कोऽपि अर्थः नास्ति अस्य श्लोकस्य। एवञ्च अतः किं प्रधानं? प्रथमतः ज्ञानम् अपेक्षितं च, वाक् तत्र ज्ञानम् अनुवर्तेत, ज्ञानस्य च वाचः च कश्चन सम्बन्धः वर्तते, तेन विना तत्र वाचा किमपि न ज्ञायते। अन्यदेकं लौकिकम् उदाहरणं दातुमिच्छामि, येन च कथं तत्र दोषाः भवन्ति इति दर्शयितुम्। इदं व्याकरणसम्बद्धम् इति कारणेन मया स्वीकृतम्। यतः बहुभिः आङ्ग्लभाषया अपि व्याकरणविचाराः पठ्यन्ते, कथं समस्या भवति इति दर्शयितुम् एकम् उदाहरणम्। इदं तु अगर्वाल् महोदयस्य कश्चन ग्रन्थः पाणिनेः विषये। तत्रत्य विषयः, तत्र अनुवादग्रन्थेषु अपि एवमेव अर्थः लिख्यते। उपाद्यमः स्वकरणे इति किञ्चित् पाणिनेः सूत्रं, तद्विषये तत्र कश्चन विचारः तेन महोदयेन लिखितः। तत्र किं न उक्तं? तत्र स्वकरणे अर्थे तत्र उपसर्गपूर्वक यमुधातोः आत्मने पदप्रत्ययः भवति इति सामान्यः अर्थः। अत्र विवाहार्थे इदं पदमस्ति, स्वकरणम् इत्यस्य विवाहः इति अर्थः। तत्र एतैः कथम् अर्थः लिख्यते? ट्रान्स्लेशन् अपि एवमेव, यत्र स्वकरणे इत्यस्य अर्थः अन्यत्र कृतः अस्ति तत्रापि एवमेव लिखितमस्ति। ट्रान्स्फर् आफ् फादर्स् डोमिनियन् ओवर् द गर्ल् टु हस्बेण्ड्, marriage meant to the
इति तत्र मनुस्मृतेः। एवञ्च किम् उच्यते अत्र महाभाष्यस्य व्याख्यानमपि क्रियते। स्वकरण इत्यस्य कः अर्थः? मेकिंग वन्स ओन व्हाट वाज नॉट सो प्रीवियसली। अस्वं यदा स्वं करोति इति भाष्यमस्ति। अतः स्वकरणम् इत्यस्य कः अर्थः इति चेत् यत् अन्यस्य यद्विषये अन्यस्य ओनर्शिप् आसीत् तत् ओनर्शिप् ट्रान्स्फरेन्स् आफ् ओनर्शिप् ट्रान्स्फरेन्स् आफ् डोमिनियन् इति स्वकरणपदस्य अर्थः इति एतैः निरूपणं कृतम्। एवं ट्रान्स्लेशन् अपि एवमेव भवति अस्य। किन्तु अत्र कः क्लेशः अस्ति? स्वकरणं नाम किं? कश्चन ददाति अन्यः स्वीकरोति, इदं स्वकरणम्। अयं सामान्यः भाष्ये विद्यमानः अर्थः अयमेव। अस्वं स्वं करोति नाम यत् अन्यस्य आसीत् तत् स्वीकरोति इति अस्य वाक्यस्य अर्थः स्वकरणपदस्य। एवञ्च दानविषये कथं चर्च्यते व्याकरणग्रन्थेषु इति उदाहरणं दर्शयामि। एवञ्च सम्प्रदानकारके विशेषेण दानस्य विषये चर्चा अस्ति। अनिराकरणात्, इदं तु वाक्यपदीयस्य श्लोकः। अनिराकरणात् कर्तुः त्यागाङ्गं कर्मणि इप्सितं प्रेरणा अनुमतिभ्यां च लभते सम्प्रदानताम् इति। अत्र कः अर्थः कृतः एतैः इति चेत् ओनर्शिप् ट्रान्स्फर् इति अर्थः वर्तते स्वकरणपदस्य इति अर्थः कृतः। किन्तु यदा व्याकरणग्रन्थेषु अथवा अन्येषु ग्रन्थेषु अपि दानविषये चर्चा क्रियते ओनर्शिप् भवेदिति नास्ति। उदाहरणार्थं व्याकरणे विद्यमानम् एकम् उदाहरणं, सूर्याय अर्घ्यं ददाति। इदम् अनिराकरणात् इत्यस्य उदाहरणं। दानं ददाति इति कदा प्रयोक्तुं शक्यते? यदि किञ्चित् दीयते, यदि कश्चन स्वीकर्ता न निराकरोति चेत् तदपि दानमेव। सूर्याय अर्घ्यं दीयते, सूर्यः कदापि न पृच्छति अर्घ्यं ददातु इति, किन्तु कदापि न निराकरोति। न निराक्रियते चेदपि तदापि दानं सम्भवति। किन्तु अर्घ्यं नाम किं? जलं। कश्चन वटुः सूर्याय अर्घ्यं ददाति। एवञ्च अत्र दीयमानं किं? जलं दीयमानं। तत्रापि कीदृशं जलं सामान्यतः दीयते? नद्यादौ विद्यमानं जलं दीयते अर्घ्यरूपेण। एवञ्च तत्र ओनर्शिप् इति किमपि न भवति। यत्र दानम् अर्घ्यप्रदानमिति अस्ति तत्र ओनर्शिप् भवेदेव इति नास्ति। तेन विनापि दानविषये चर्चा भवितुमर्हति शास्त्रे। सूर्याय अर्घ्यं ददाति, केवलं न निराकरोति इति कारणेन अत्र ददाति इत्यस्य प्रयोगः क्रियते। इदमपि अस्वं स्वं इति अर्थः सर्वत्रापि यत् मदीयमासीत् तत् अन्यस्मै ददामि। मदीयम् इत्यस्य कः अर्थः? मत्सम्बन्धः, मया सह कश्चन सम्बन्धः आसीत् पूर्वं, सः सम्बन्धः इदानीं नास्ति। एतावानेव अर्थः सर्वत्रापि। एवम् अन्यः कश्चन प्रसिद्धं वाक्यं, खण्डिकोपाध्यायः शिष्याय चपेटां ददाति। चपेटा नाम का? तत्र हस्तेन ताडनं, सा चपेटा इति कथ्यते। अत्रापि ददाति इति प्रयुज्यते। एवं चतुर्थी अपि भवति एतादृशवाक्येषु अपि। शिष्याय हस्तेन ताडयति इत्यर्थे शिष्याय चपेटां ददाति। एवञ्च अत्रापि इदमपि दानमेव, चपेटा दानं। किन्तु अत्र किमपि अत्र अस्वं नाम पूर्वं मम निकटे आसीत्, इदानीं तस्मै ददामि। किमर्थं ददाति? अग्रे सः सम्यक् पठेत् इति कारणेन अत्र चपेटां ददाति। एवं नाम दानविषये यदा चर्चा क्रियते व्याकरणग्रन्थेषु कुत्रापि तत्र अस्वं स्वं सम्पद्यते इति उक्तं चेदपि ओनर्शिप् इति आश्रित्य कुत्रापि चर्चा न क्रियते। तत् अप्रधानं दानक्रियायां। किन्तु यदा एतस्य ट्रान्स्लेशन् क्रियते, एतादृशसूत्राणाम् उपाद्यमस्वकरणे इत्यादि ट्रान्स्लेशन् क्रियते, ये कुर्वन्ति ते अन्यमर्थम् आनयन्ति। ओनर्शिप् इत्यादि अर्थम् आनीय एतस्य अर्थं निरूपयन्ति। एवञ्च तदा किं भवति? सूत्रस्य कस्य अन्यः एव अर्थः जातः। यः अर्थः अत्र नास्ति, तादृशः कश्चन नूतनः अर्थः अस्य सूत्रस्य आगतः। इदं किमर्थं वदन् अस्मि इति चेत् कथम् अस्माभिः अर्थः निर्णीयते।
अर्थनिर्णयार्थम् एकं पदं स्वीकृत्य अर्थः निर्णयितुं न शक्यते। अर्थनिर्णयार्थं बहवः अंशाः ज्ञातव्याः भवन्ति। यदा स्वकरणे इति पदस्य अर्थः निर्णीयते, केवलं स्वकरणे भाष्ये एकं वाक्यमस्ति एतावत् स्वीकृत्य अहम् अर्थं वदामि इति चेत् न शक्यते। कथं व्याकरणे दानविषये चर्चा अस्ति इति यदि न ज्ञायते, केवलं वाक्यं स्वीकृत्य अस्य अयमर्थः इति यदि उच्यते, तत् किं ज्ञापयति? ज्ञानं नास्ति इति केवलं दर्शयति। यथार्थज्ञानं नास्ति। यदा यथार्थज्ञानं न भवति तदा वाचा किमपि न प्रकाश्यते। पूर्वं यथा मया उदाहरणं दर्शितं तद्वत् भवति। अर्थात् ज्ञानस्य वाचः कोऽपि सम्बन्धः न भवति। तादृश वाक्प्रयोगेण किमपि न ज्ञायते। अतः वाक् सर्वदा ज्ञानेन अर्थात् यथार्थज्ञानेन सह सम्बद्धा भवेत्। तदा एव तादृशी वाक् किमपि प्रकाशयति, अथवा तादृश वाक्प्रयोगेण अस्माकमपि किञ्चित् ज्ञानं लभ्यते। अतः एवञ्च तर्हि व्याकरणस्य स्थानं किं, व्याकरणस्य महत्त्वं किम् इति चेत्, व्याकरणं किं करोति? ज्ञानानुविद्धा वाक् कथं प्रयोक्तव्या, अथवा कथं शिष्टैः वाक् प्रयुक्ता, ज्ञानानुविद्धा वाक् कथं शिष्टैः प्रयुक्ता इति प्रदर्शयति। शिष्टाः नाम के? तत्र पूर्वमपि इदम् आगतं। भाष्ये विद्यमानं वाक्यम्। एतस्मिन् आर्यावर्ते आर्यनिवासे ब्राह्मणाः कुम्भीधान्याः अलोलुपाः अगृह्यमाणकरणाः किञ्चिदन्तरेण कस्याचित् विद्यायाः पारङ्गताः तत्र भवन्तः शिष्टाः। एवञ्च बहवः अंशाः सन्ति, केवलम् एकम् अंशं स्वीकरोमि अत्र। विद्यायाः पारङ्गताः ते भवन्तः शिष्टाः। ये कस्याचित् विद्यायां पारङ्गताः ते शिष्टाः। तैः यादृशी वाक् प्रयुज्यते तादृशी वाक् अष्टाध्याय्या निरूप्यते। एवञ्च विद्यायां ये पारङ्गताः तेषां वाक् अष्टाध्याय्या निरूप्यते इत्यतः तादृशः वाचः विषये चिन्तनेन अस्माकमपि विद्या प्राप्यते। ज्ञानस्य च वाचः च कश्चन सम्बन्धः अस्ति इति मया उक्तं। ज्ञानस्य वाचः सम्बन्धः अस्ति। तादृशवाचः विषये एव व्याकरणे चर्चा क्रियते इत्यतः एतादृशवाचः विषये अथवा व्याकरणस्य अध्ययनेन अस्मभ्यमपि किञ्चित् ज्ञानं प्राप्यते। अन्यथा किं भवति? यथा तत्र अगर्वाल् महोदयस्य दर्शितं, तत्र वाचः ज्ञानस्य कोऽपि सम्बन्धो नास्ति। वागस्ति, किन्तु अयथार्थज्ञानेन उत्पन्ना वागस्ति। यद्यपि व्याकरणविषये अस्ति, किन्तु ज्ञानेन सह सम्बन्धो नास्ति। तादृशवाचः अध्ययनेन ज्ञानं न प्राप्यते, इतोपि अयथार्थज्ञानमेव वर्तते। अतः किन्तु व्याकरणं किं करोति इति चेत्, ये शिष्टैः यः प्रयोगः, शब्दाः प्रयुक्ताः, ते प्रयोगाः कीदृशाः इति व्याकरणं प्रदर्शयति। एवञ्च अत्र अग्रिमवाक्यमस्ति। यदि तर्हि शिष्टाः शब्देषु प्रमाणं किम् अष्टाध्याय्या क्रियते? शिष्टपरिज्ञानार्थ अष्टाध्यायी। अष्टाध्याय्याः प्रयोजनं किम्? अष्टाध्याय्याः अथवा व्याकरणस्य अध्ययनेन शिष्टाः कथं वाचं प्रयुञ्जते इति अस्मभ्यं ज्ञायते। एवञ्च अस्माभिः कथं वाक् प्रयोक्तव्या, अथवा के शिष्टाः, कैः प्रयुक्ता वाक् अनुसर्तुं योग्या इति अस्मभ्यं ज्ञायते। अग्रे कथं पुनः अष्टाध्याय्या शिष्टाः शक्याः विज्ञातुम्? अष्टाध्यायी मदीयानः अन्यं पश्यति अनधीयानं ये वा अस्यां विहिताः शब्दाः तान् प्रयुञ्जानं सः पश्यति नूनमस्य देवानुग्रहः स्वभावो वा योऽयं न च अष्टाध्यायी मदीते ये च अस्यां विहिताः शब्दाः तान् प्रयुङ्क्ते नूनमयम् अन्यानपि जानाति इति। एवं शिष्टपरिज्ञानाध्यायी कश्चन योग्यान् शब्दान् प्रयुङ्क्ते चेत्, ये शब्दाः अष्टाध्याय्या तत्र उक्ताः निरूपिताः तादृशानेव शब्दान् कश्चन प्रयुङ्क्ते चेत् सः शिष्टः इति ज्ञायते। तादृशशिष्टैः यादृशः प्रयोगः क्रियते तादृशाः प्रयोगाः अस्माभिः अपि कर्तुं योग्याः। ते अस्माभिः शब्दविषये अनुसर्तुं योग्याः। किमर्थं?
ते विद्यायाः पारङ्गताः, ते शिष्टाः भवन्ति। एवञ्च ज्ञानस्य च भाषायाः वाचः च तेषां वाचि ज्ञानेन सह कश्चन सम्बन्धः अस्ति। तादृशवाचः प्रयोगं यदि वयं कुर्मः, तादृश्याः वाचः विषये यदि अस्माभिः चिन्तनं क्रियते, अस्मभ्यमपि ज्ञानं प्राप्यते। अतः व्याकरणस्य किं प्रयोजनम् इति विषये वाक्यपदीय विस्तरेण चिन्तितम्। कांश्चन श्लोकान् पठामः। हस्तस्पर्शादिवान्धेन विषमे पथि धावता अनुमानप्रधानेन विनिपातो न दुर्लभः। केवलम् अनुमानमाश्रित्य यदि कश्चन गच्छति तर्हि निश्चयेन सः पतति। विषमे पथि धावता अन्धेन, कश्चन अन्धः विषमे असमीचीने मार्गे गच्छन् अस्ति, सः निश्चयेन पतति। हस्तस्पर्शमात्रादेव सः पतति। एवम् अनुमानप्रधानेन, केवलम् अनुमानमाश्रित्य, यथा इदानीम् अस्य वाक्यस्य अयम् अर्थः अहम् अनुमिनोमि इति केवलम् अर्थः उच्यते चेत् तदा तत्र शिष्टैः कथं प्रयोगः कृतः, कथम् एतद्विषये आलोचनं कृतम् इति यदि न ज्ञायते निश्चयेन पतनं भवति। अतः किं कर्तव्यं, व्याकरणेन किं क्रियते, तस्मात् अकृतकं शास्त्रं स्मृतिं च सनिबन्धनाम् आश्रित्य आरभ्यते शिष्टैः शब्दानाम् अनुशासनम्। एवञ्च व्याकरणं शब्दानुशासनम् इति कथ्यते। शब्दानुशासनं शिष्टैः आरभ्यते। किमाश्रित्य आरभ्यते? अकृतकं शास्त्रम्, अकृतकं शास्त्रं वेदः, स्मृतिं च सनिबन्धनाम्, उपांग सहित स्मृतिः, इदं सर्वमाश्रित्य, अर्थात् शिष्टैः कथं शब्दाः प्रयुक्ताः इति आश्रित्य शब्दानुशासनम् आरभ्यते। अतः शब्दानुशासनेन, शब्दानुशासनस्य अध्ययनेन तत्र शिष्टैः कथं व्यवहारः कृतः इति परिज्ञानं भवति। तेन शब्दद्वारा वयं ज्ञानं प्राप्तुं शक्नुमः। एवञ्च अग्रेपि साधुत्वज्ञानविषया सेयं व्याकरणस्मृतिः अविच्छेदेन शिष्टानाम् इदं स्मृतिनिबन्धनम्। के शब्दाः साधवः इति अनेन व्याकरणेन ज्ञायते। अविच्छेदेन शिष्ट, इदं शिष्टानाम् अविच्छेदेन, किञ्च शिष्टैः यथा प्रयोगः कृतः ते प्रयोगाः व्याकरणस्मृतौ वर्तन्ते। अतः शिष्टप्रयोगमनुसृत्य एषा स्मृतिः वर्तते। अतः तैः यथा शब्दः प्रयुक्तः तथा अस्माभिरपि शब्दः प्रयोक्तव्यः। तस्य अर्थः अन्यैः शब्दैः अर्थाः कदाचित् न ज्ञायन्ते वा, ज्ञायन्ते। अतः एव उच्यते शिष्टेभ्यः आगमात् सिद्धाः साधवः धर्मसाधनम् अर्थ प्रत्यायन अभेदेपि विपरीतास्तु असाधवः। कदाचित् अन्यैः शब्दैः अपि, शिष्टैः अप्रयुक्तैः शब्दैः अपि अर्थज्ञानं भवेत्, किन्तु साधुशब्दाः, शिष्टैः ये शब्दाः प्रयुक्ताः ते एव शब्दाः अस्माभिः प्रयोक्तव्याः। कदाचित् अर्थज्ञानं भवितुमर्हति चेदपि तत्र धर्मसाधनत्वं शिष्टैः यादृशाः शब्दाः प्रयुक्ताः तादृश शब्दानामेव वर्तते। अतः शिष्टास्तु तद्विषये विचार्य, अतः अत्र पूर्वमुक्तं खलु कीदृशाः शिष्टाः इति, एवञ्च शास्त्रपारङ्गताः इत्यादिकं, कस्याचित् विद्यायां निष्णाताः इत्यादिकम् उक्तं। तादृशैः यादृशशब्दाः प्रयुक्ताः ते शब्दाः अस्माभिः प्रयोक्तव्याः। तादृशशब्दाः कथं ज्ञायन्ते इति चेत् व्याकरणस्मृत्या ज्ञायन्ते। एवञ्च व्याकरणं किं करोति तर्हि इति चेत् कायवाग्बुद्धिविषयाः ये मलाः समवस्थिताः चिकित्सालक्षणाध्यात्म शास्त्रैः तेषां विशुद्धयः। वाचि विद्यमानं मलं दूरीकरोति। शरीरे विद्यमानं मलं चिकित्साशास्त्रेण, आयुर्वेदशास्त्रेण दूरीक्रियते। एवं वाचि विद्यमानं मलं लक्षणशास्त्रेण अर्थात् व्याकरणशास्त्रेण दूरीक्रियते। बुद्धो विद्यमानं मलम् अध्यात्मशास्त्रेण, वेदान्तादि शास्त्राणि वर्तन्ते, तेन दूरीक्रियते। अतः व्याकरणस्मृतेः प्रयोजनं किम् इति चेत् वाङ्मलस्य
दूरीकरणं निवारणमेव व्याकरणशास्त्रस्य लक्ष्यं। कथं तत् करोति? शिष्टप्रयोगानां शिष्टैः कथं शब्दाः प्रयुक्ताः इत्यस्य निरूपणद्वारा वाचि विद्यमानं मलं दूरीकरोति। एवञ्च अस्माभिरपि सम्यक्तया शब्दाः प्रयोक्तुं शक्यन्ते। अतः एव अत्र व्याकरणस्य महत्त्वं अत्र उच्यते। एवञ्च ज्ञानस्य वाचः च कश्चन सम्बन्धः अस्ति। तत्र विद्यायां ये पारङ्गताः तैः प्रयुक्ता वाक् व्याकरणेन निरूप्यते इत्यतः व्याकरणस्य अध्ययनेन वस्तुतः वयं ज्ञानम् एव प्राप्तुं शक्नुमः। अतः आसन्नं ब्रह्मणः तस्य तपसाम् उत्तमं तपः प्रथमं छन्दसामङ्गं प्राहुः व्याकरणं बुधाः। ज्ञानिनः किं वदन्ति? तस्य ब्रह्मणः आसन्नं, ब्रह्मणः प्राप्त्यर्थम् इदं साधनम् इति उच्यते। अत्यन्तं समीपे विद्यमानं। किमर्थं? ज्ञानस्य शब्दस्य च कश्चन सम्बन्धः अस्ति। अतः अनयोः सम्बन्धः वर्तते इति कारणेन शब्दविषये विचारं कुर्वन्तः वयं ब्रह्म एव प्राप्तुं शक्नुमः, तन्निकटं गन्तुं शक्नुमः। अतः ब्रह्मणः आसन्नमिदं। तपसाम् उत्तमं तपः, तपः करणीयं चेत् कुत्रापि गत्वा उपवेष्टव्यं नास्ति। व्याकरणाध्ययनमेव तपसाम् उत्तमं तपः, अन्यत् किमपि तपः अत्र नापेक्षितं। तपसाम् उत्तमं तपः, छन्दसां प्रथमम् अङ्गं व्याकरणं प्राहुः। यञ्च अङ्गेषु शिक्षा व्याकरणम् इत्यादि अङ्गानि वर्तन्ते, तेषु प्रथमम् अङ्गं व्याकरणम् इति अतः एव ज्ञानिनः बुधाः वदन्ति। एवञ्च प्राप्तरूपविभागायाः यः वाचः परमः रसः यत्तत् पुण्यतमं ज्योतिः तस्य मार्गः अयम् आञ्जसः। वाचः वस्तुतः वाक् ज्ञानमेव, अतः एव परावाक् इति पदमस्ति। परा, पश्यन्ति, मध्यमा, वैखरी इत्यादि पदानि श्रुतानि स्युः। परा वाक् नाम ज्ञानस्वरूपा एषा वाक्। किन्तु सा वाक् बहूनि रूपाणि प्राप्नोति। वैखरी रूपेण मया या वाक् प्रयुज्यमाना अस्ति एषा वैखरी। क ख इत्यादि वर्णभेदाः वर्तन्ते, एषा वैखरी वाक्। पराया वाक् तस्याः एव इदं स्वरूपं वैखरी वाक् अपि। अतः एवं बहुषु रूपेषु एषा वाक् दृश्यते। प्राप्तरूपविभागायाः बहूनि रूपाणि दृश्यन्ते। विभागायाः वाचः यः परमः रसः यत् ज्योतिः तत् पुण्यतमं तस्य अयं मार्गः आञ्जसः। पराया वाक् अस्ति यत् वाचः यथार्थं स्वरूपमस्ति, तत्स्वरूपं ज्ञातुम् अयम् अर्थात् व्याकरणस्मृतिः अथवा व्याकरणम् आञ्जसः मार्गः, क्षिप्रः मार्गः। शीघ्रतया व्याकरणद्वारा वयं पराया वाक् वर्तते, वाचः यत् अत्यन्तं शुद्धं स्वरूपं ज्योतिस्वरूपं यद् वर्तते तत् वयं ज्ञातुं प्राप्तुं शक्नुमः। अतः तत् द्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते। एवञ्च व्याकरणमित्येतत् अपवर्गस्य द्वारम्। व्याकरणमिति यथा वयं ग्रामर् इति उच्यते तत्तु अत्यन्त निकृष्ट व्यवहारः। संस्कृते व्याकरणस्य स्थानम् अन्यत्। एवञ्च व्याकरणम् अपवर्गस्य मोक्षस्य द्वारं। किमर्थं मोक्षस्य द्वारम् इति उच्यते? इदानीं मया निरूपितं। भाषायाः वाचः ज्ञानस्य च कश्चन सम्बन्धः अस्ति, ज्ञानानुविद्धा वाक्। अतः वाचः विषये आलोचनेन ज्ञानं तद्वारा अपवर्गमपि वयं प्राप्तुं शक्नुमः। अतः अपवर्गस्य द्वारमिदं। वाङ्मलानां चिकित्सितं, वाचि विद्यमानमलानि मलं दूरीकरोति। सर्वविद्यानां पवित्रम्, अतः एव श्रेष्ठम्। अधिविद्यं प्रकाशते। विद्यासु बह्वीषु विद्यासु व्याकरणं प्रकाशते, विशेषरूपेण तिष्ठति। एवञ्च अत्र अतीतविपर्यासः छन्दस्यः आत्मा छन्दसां योनिं छन्दोमयीं तनुं केवलाम् अनुपश्यति। व्याकरण अध्ययनेन अतीतविपर्यासः, भ्रमस्य निवारणं भवति। विपर्यासो नाम भ्रमः।
भाषायाः वाचः विषये आलोचनं कुर्वन्तः वयं तत्र भ्रमः अपि अस्माकं निवारितो भवति। कथं शब्दाः प्रयोक्तव्याः इदानीं मया दर्शनं कृतं ब्रह्मणः जिज्ञासा नाम वाचः विषये आलोचनेन तत्र ज्ञानमपि वर्धते। अतः भ्रमस्य एवं प्रयोक्तुं शक्यते एवं प्रयोक्तुं न शक्यते इति ज्ञानं वर्धते इत्यतः भ्रमः अपि न्यूनः भवति। अतः अतीतविपर्यासः तत्र केवलां वाचं केवला वाक् परा वाक् तां द्रष्टुं शक्नोति अनुपश्यति। अतः अन्ते यदेकं प्रक्रियाभेदैः बहुधा प्रविभज्यते तत् व्याकरणमागम्य परं ब्रह्म अधिगम्यते। यत् एकं प्रक्रियाभेदैः बहुधा प्रविभज्यते तत् परं ब्रह्म व्याकरणमागम्य अधिगम्यते। प्रक्रियाभेदेन बहूनि संस्कृते कति पदानि वर्तन्ते वक्तुं न शक्यते। प्रक्रियाभेदेन अस्य अनन्तरूपता अपि अस्ति भाषायाः। किन्तु अस्याः विषये वाचः विषये आलोचनेन परब्रह्म अपि ज्ञातुं शक्यते। यत् एकं प्रक्रियाभेदे एका एव वाक् वस्तुतः परा वाक् तस्याः एव बहूनि रूपाणि बहुधा परिविभज्यते तत् परं ब्रह्म व्याकरणमागम्य व्याकरणज्ञानेन अधिगम्यते। इत्येवं तत्र व्याकरणस्य महत्त्वम् अथवा व्याकरणस्य ब्रह्मज्ञानसाधनत्वं वाक्यपदीये चर्च्यते। अतः एव व्याकरणं दर्शनम् इत्यपि उच्यते। व्याकरणं केवलं तत्र शब्दव्युत्पादकं न, व्याकरणं दर्शनं यथा अद्वैतादि दर्शनानि वर्तन्ते एवं व्याकरणमपि दर्शनम् इति परिगण्यते। तत्सम्बद्धाः श्लोकाः मया अत्र निरूपिताः। एवञ्च शब्दार्थसम्बन्धविषये चर्चा आरब्धा ह्यः। कथम् अर्थः निर्णीयते इत्यतः आरभ्य अर्थशब्दस्य ज्ञानस्य च कश्चन सम्बन्धः वर्तते इति उक्तम्। ज्ञानस्य शब्दस्य च कश्चन सम्बन्धः अस्ति इति कारणेनैव शब्दविषये विचारं कुर्वन्तः वयं ज्ञानं प्राप्तुं शक्नुमः। अतः वाचः यत् यथार्थं स्वरूपमस्ति परा वाक् या वर्तते तामपि वाचं व्याकरणाध्ययनेन भाषाविषये चिन्तनेन वयं प्राप्तुं शक्नुमः इति उक्त्वा तत्र विरम्यते। इतः परं तत्र समारोपकार्यक्रमः अस्ति अतः तत्र विरमामि। धन्यवादः। अत्र ये संशयाः भवन्ति तेषां आम् यदि केऽपि प्रश्नाः सन्ति चेदपि वदति। नानार्थ विश्वगुरुदर्शनपुकारेण रचितं पुस्तकं राघवयादवीयम् इति अनुलोमे पठ्यते चेत् रामायण अधिगम्यते। पदानां प्रतिलोमेन यादवचरितं तु अधिगम्यते।